सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् भगवान् श्रीकृष्णः दर्पणस्य पुरतः स्थित्वा स्वस्य अलङ्करणे मग्नः आसीत्। एतद् दृष्ट्वा तस्य आप्तः सेवकः अपृच्छत्, किम् एतदार्य? किमर्थम् अद्य दर्पणस्य पुरतः स्थित्वा विशेषालङ्कारे प्रवृत्तिः दर्श्यते? विशिष्टानि आभरणानि अपि धृतानि। कः विशेषः? किं कापि नूतना गोपिका द्रष्टव्या इति। तदा कृष्णः अवदत्, अद्य दुर्योधनः द्रष्टव्यः, तदर्थम् अयम् अलङ्कारः इति। दुर्योधनदर्शनस्य अस्य अलङ्कारस्य च कः सम्बन्धः? सेवकः अपृच्छत्। प्रभावं जनयितुम् एतत् सर्वम् अपेक्षते इति हसन् अवदत् कृष्णः। तन्नाम इति साश्चर्यम् अपृच्छत् सेवकः। मम भक्ताः अन्ये च मम अन्तरङ्गं पश्यन्ति, अतः तेषां दर्शनावसरे अलङ्कारादीनां न आवश्यकता। प्रभावः जनयितव्यः अपि न भवति तत्र। किन्तु दुर्योधनः न अन्तरङ्गदर्शी, तस्मिन् प्रभावं जनयितुम् एतत् सर्वम् आवश्यकमेव, अन्यथा सः मयि अनादरम् उपेक्षां वा प्रदर्शयेत् इति विवृतवान् कृष्णः। भवादृशः श्रेष्ठः जनः किमर्थं तादृशं जनं द्रष्टुं स्वयं गच्छेत्? सन्देशप्रेषणेन सह अत्र आनाय्यताम्। सः आगत्य भवद्दर्शनं प्राप्नोतु नाम। सः एव उचितः मार्गः ननु इति अवदत् सः आप्तसेवकः। अन्धकारः कदापि प्रकाशसमीपं न आगच्छति। यत्र अन्धकारः स्यात् तत्र प्रकाशेन स्वयं गन्तव्यम्। तदा एव अन्धकारस्थले प्रकाशः दृश्येत। मया दुर्योधनस्य समीपे गम्यते। तदीयस्य अहङ्कारस्य अधर्माचरणस्य च दूरीकरणाय। अहङ्कारादिग्रस्ताः अस्मत्समीपम् आगच्छेयुः इति अपेक्षा न उचिता। अस्माभिः एव तत्र गन्तव्यम् इति अवदत् कृष्णः। भवतः कार्यनीतिः एव विलक्षणा। तस्याः आन्तर्यं ज्ञातुं न शक्यते अस्मादादिभिः इति स्वगतं वदन् ततः निर्गतवान् सः आप्तसेवकः।